శ్రీ బాల వాంఛాదాత్రి స్తోత్రం. విద్యాక్షమాలా సుఖపాలముద్రా రాజత్కరాం కుంద సమాన కాంతిం ముక్తా ఫలాలంకృత శోభనాంగీం బాలాం భజే వాగ్మయ సిద్ధిహేతోః భజే కల్పవృక్షాద ఉద్దీపురత్రాసనే సన్నిషన్నాం మదాగూర్నితాక్షీం करैर्बीजपूरं कपोलेषु चापं सपाशाङ्कुशां रक्तवर्णां ददानां व्याख्यानमुद्रामृतकुम्भविद्याम् अक्षस्रजं सन्ददतीं कराब्जैः चिद्रूपिणीं शारदचन्द्रकान्तिं बालां भजे मौक्तिकभूषिताङ्गीं पाशाङ्कुशौ पुस्तकमक्षसूत्रं करैर्दधानां सकलामराज्यां रक्तां त्रिनेशां शशिशेखरां तां भजे किल ते त्रिपुरां च बालाम् आरक्तां शशिखण्डमण्डितजटाजूटानुबद्धस्रजं बन्दूकप्रसवारुणाम्बरधरां रक्ताम्बुजाद्यासिनीं त्वां ध्यायामि चतुर्भुजां त्रिनयनामापीनरम्यस्तनीं मध्ये निम्नवलित्रयाङ्गिततनुं त्वद्रूपसम्पत्तये आधारे तरुणार्कबिम्बरुचिरं सोमप्रभवं वाग्भवं बीजं मन्मथमिन्द्रगोपकणिभं हत्पङ्कजे संस्थितं रन्दे ब्रह्मपदे च शाक्तमपरं चन्द्रप्रभाभासुरं ये ध्यायन्ति पदत्रयं तव शिवेन् ते यान्ति सूक्ष्मं पदं रक्ताम्बरां चन्द्रकलावतंसां समुद्य दादित्यनिभां त्रिनेत्रां विद्याक्षमालाभयदानहस्तां ध्यायामि बालामरणाम्बुजस्थाम् अकलङ्क शशाङ्खाभात्रक्षा चन्द्रकलावती मुद्रापुस्तलसद्वाहा पातु मां परमा कला मातुलिङ्गपयोजन्महस्तां कनकसन्निभां पद्मासनगतां बालां ध्यायामि धनसिद्धये वरपीयूषकलशपुस्तकाभीतिधारिणीं सुधां स्वन्त्रीं ज्ञानाप्ते ब्रह्मरन्ध्रे विचिन्तये शुक्लाम्बरदं शशाङ्काभं ध्यायाम् आरोग्यदायिनीं शृणिपाशधरां देवीं रत्नालङ्कारभूषिताम् अकारादिक्षकारान्तवर्णाभयवशालिनीं प्रसन्नामरुणामीक्षे सौमनस्य प्रदां शिवां पुस्तकजपवटहस्ते वरदाभयचिह्नबाहुलते कर्पूरामलदेहे वागीश्वरी चोदयाशु मम चेतः इति श्रीबालावाञ्छादात्री स्तोत्रम्।